सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमं दशकं प्रथमः श्लोकः। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। पदच्छेदः। स्थितः सः कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्वित् इदम् अम्बुधौ उदितम् इति अनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनताम् अगात् विकसदष्टदृष्ट्यम्बुजाम्। अन्वयः। तव नाभिपङ्केरुहेः स्थितः सः कमलोद्भवः अम्बुधौ इदं कुतस्वित् उदितमिति अनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः विकसदष्टदृष्ट्यम्बुजां चतुर्वदनताम् अगात्। अस्मिन् दशके वृत्तं पृथिवी, ब्रह्मणः तपः भुवननिर्मितिं च वर्णयति। अष्टमे दशके वर्णितप्रकारेण पाद्मकल्पे प्रादुर्भूतस्य ब्रह्मणः अनन्तरव्यापारान् अत्र सूचयति। भगवतः नाभिकमलात् उत्पन्नस्य ब्रह्मणः प्रवृत्तिं कथयति। कमलोद्भवः चतुर्वदनताम् अगात्। ब्रह्मा कथं चतुर्मुखो जातः पठामः। तव नाभिपङ्केरुहेः स्थितः सः कमलोद्भवः तव भगवतो विष्णोः श्रीनारायणस्य नाभिपङ्केरुहे, नाभिभवं पङ्केरुहं तस्मिन् पङ्केरुहं पद्मं पद्मकर्णिकायां नाभिकमले हि अयं वाक्यालङ्कारे नाभिपङ्केरुहेः स्थितः वर्तमानः सः पूर्वोक्तः कमलोद्भवः, कमले उद्भवः यस्य सः ब्रह्मा पद्मजन्मा कमलभूः। सः किमपि चिन्तयति। किम्? अम्बुधौ इदं कुतस्वित् उदितम् इति। अम्बुधौ प्रतिपादितचरे एकार्णवे पूर्वस्मिन् दशके प्रतिपादिते महार्णवे जलसमूहे अम्बूनि धीयन्तेऽत्र इति। अम्बुधिः समुद्रः, तस्मिन् अम्बुधौ इदं कुतस्वित् उदितम्, इदम् एतत् अम्बुधौ दृश्यमानम् इदम् अम्बुजं कुतस्वित् उदितं, कस्मात् अधिष्ठानात् उत्पन्नं, कुतः स्यात्। स्वित् अयं वितर्के, स्वित् प्रश्ने च वितर्के च ऊहे संशये स्वित् प्रयोगः। कुतः स्वित् उदितम्, उत् उपसर्गः इणगतौ धातुः क्त प्रत्ययः। उत्पन्नम् उदितम् इति इत्येतत् उत्तरं प्राप्तवान् वा न इति अनालोकयन् अपश्यन् कुतः उदितम् इति अजानन् अग्रे ब्रह्मणः चतुर्वदनत्वप्राप्तौ हेतुं वर्णयति। तदीक्षणकुतूहलात्, तस्य ईक्षणम् अवलोकनं, तत्र कुतूहलात् अम्बुजस्य उत्पत्तिस्थानवीक्षणे कौतुकात्, कमलोत्पत्तिस्थानस्य अवलोकने कौतुकात् प्रतिदिशं, दिशं दिशं प्रति वीप्सायाम् अव्ययीभावसमासः।
चतस्रषु दिक्षु इति यावत् प्रतिदिशं विवृत्ताननः विवृत्तं विवलितम् आननं येन सह विवृत्तं तिर्यक्चलितम् आननं विवृत्तमुखः सन् अधिष्ठानस्य अनालोकनम् आनन विवृत्तौ हेतुः आनन विवृत्तिश्च चतुर्वदनता प्राप्तौ हेतुः इति विवृत्ताननः सन् विकसदष्टदृष्टि अम्बुजां चतुर्वदनताम् अगात् विकसदष्टदृष्टि अम्बुजां विकसन्ति उन्मीलितानि अष्टौ दृष्टयः नाम नयनानि एव अम्बुजानि दृष्टि अम्बुजानि नेत्रकमलानि यस्याः ताम् उन्मीलित अष्टसङ्ख्याक नयनारविन्दां चतुर्वदनतां चत्वारि वदनानि मुखानि यस्य सः तस्य भावः तत्ता तां चतुर्वदनताम् अगात् इणगतौ धातुः परस्मैपदे प्रथमपुरुषे एकवचनं रूपम् प्रापत् प्राप्तवान् चतुर्वदनता प्राप एवं पद्मजः चतुर्मुखः जातः चत्वारि मुखानि सन्ति चेत् अष्टनेत्राणि अपि भवन्ति ननु अतः विकसदष्टदृष्टि अम्बुजां चतुर्वदनताम् अगात् भगवतः नाभिकमलकर्णिकामध्ये वर्तमानस्य ब्रह्मणः चतस्रषु दिक्षु युगपत् वीक्षणकौतुके सति चत्वारि वदनानि प्रादुरासन् इत्यर्थः भागवते श्लोकोऽस्ति तस्यां स च अम्भोरुहकर्णिकायाम् अवस्थितो लोकम् अपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रश्चत्वारि लेभे अनुदिशं मुखानि इति अम्भोरुहकर्णिकायां तस्याम् अवस्थितः सः ब्रह्मा लोकं पूर्वस्मिन् कल्पे सृष्टं लोकम् अपश्यमानः परिक्रमन् व्योम्नि आकाशे विवृत्तनेत्रः अनुदिशं प्रतिदिशं चत्वारि मुखानि आननानि लेभे प्राप्तवान् भगवतः विष्णोः नाभिकमलकर्णिकायां वर्तमानः सः ब्रह्मा अत्र एकार्णवे दृश्यमानस्य अम्बुजस्य अधिष्ठानं किमिति चिन्तयन् अस्य कारणं किमपि सम्भवेत् इति निश्चिन्वानः तथापि किमपि द्रष्टुम् अशक्तः कमलोत्पत्तिस्थानस्य दर्शने कुतुकी सन् प्रतिदिशं विवृत्तमुखः सन् अत एव चतुराननत्वम् आप इति सारः आचार्यैः सूचितः स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगात् विकसदष्टदृष्टि अम्बुजाम् ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।